तावत् किञ्चित् भवत्याः अपि जिज्ञासा स्यात् तावती न। अस्तु, सर्वेषामपि हार्दं हार्दं स्वागतम् अस्ति अद्यतन द्वितीयस्तरस्य सद्यस्क कक्षायां। गतदिवसे किं किं पठितवन्तः, कस्यचित् स्मरणे अस्ति चेत् वदन्तु। विभक्ते अनियर प्रत्यय, अनियर प्रत्यय पठितवन्तः। इतोपि चलन्तु। गतदिवसे वयम् आत्मनेपदीनां धातूनां विधिलिङ्गकारस्य रूपाणि दृष्टवन्तः। तत्र वयं एकस्य इदानीं कश्चित् वदेत् एकं रूपम्, अनन्तरं वयम् अग्रे चलिष्यामः। कश्चिदेकः विधिलिङ्गलकारस्य कः वक्तुमिच्छति? प्रिया महोदया। विद धातुः विधिलिङ्गलकारः। आम् महोदय। विद धातु प्रथम पुरुषः, भवान् विद्येत् विद्येत्, भवन्तौ विद्येताम्, भवन्तः विद्येरन्, त्वं विद्विते। दोषाः भवन्ति इत्युक्ते भवती न दृष्टवती न। इदानीं भवती पश्यतु। शिक्षानायक चार्जर शिक्षानायक अंतर्जालीय समस्या अस्ति। अस्तु, चलतु तर्हि अहमेव वदामि, अन्यः कश्चित् न वक्तुम् इच्छति चेत् न। विद्येत विद्येयातां न, या अपि भविष्यति। विद्येत विद्येयातां विद्येरन्, विद्येथाः विद्येयाथां, विद्येध्वं, विद्येय विद्येवहि विद्येमहि। तर्हि विद्येत विद्येयातां विद्येरन्, विद्येथाः विद्येयाथां विद्येध्वम्। अत्र किमस्ति? याताम् अस्ति द्विवचने, मध्यमपुरुषे याथाम् अस्ति न। अत्र विद्येरन् यथा अभवन् इति तत्र भवति स्म न। अपठन्, अगच्छन् नाम भूतकाले न, लङ्लकारे, किन्तु अत्र विधिलिङ्गलकारे एवं चिन्तयामः। विद्येरन्। अनन्तरं विद्येध्वम् इति भवति, यूयं विद्येध्वम्। विद्ये विद्ये भविष्यति सर्वत्र। अनन्तरं कुत्र? ता यातां रन्, थाः याथां ध्वं, य वहि महि इति स्मरन्तु। अनेन समस्या मन्ये न भविष्यति। चलन्तु, एतत् सर्वं पठितवन्तः। अनन्तरं वयम् अनियर प्रत्ययस्य वाचनं कुर्वन्तः। अनियर प्रत्ययस्य वाचनं चलति स्म न, अथवा समाप्तिः? न महोदय, केवलं पुल्लिङ्गं समाप्तम्। अस्तु, चिन्ता मास्तु। तर्हि अनियर प्रत्ययस्य वयं पुल्लिङ्गे तत्र दृष्टवन्तः। स्त्रीलिङ्गे नाम नपुंसकलिङ्गे अभवत् एव, पुल्लिङ्गे अभवत्, स्त्रीलिङ्गे अवशिष्टम्। तु स्त्रीलिङ्गे किमस्ति? अत्र वार्ता करणीया, लज्जा करणीया, आकारान्तः, इकारान्तः, उकारान्तः, ऋकारान्तः। स्त्रीलिङ्गे यत् पदं भवति
तस्मिन् अनियर् प्रत्ययं योजयित्वा वयम् अत्र करणीया यथा प्रतिज्ञा करणीया, मन्त्रणा करणीया, युक्तिः करणीया, सत्सङ्गतिः करणीया, तत्र करणीया इति अनेन तत्र ज्ञानं भवति। अनियर प्रत्ययं योजयित्वा तत्र किं कर्तुं शक्नुमः न तर्हि वार्ता करणीया, अर्चना करणीया, उन्नतिः करणीया, अनियर प्रत्ययस्य अत्र प्रयोगः अस्ति। भवन्तः अनियर प्रत्ययस्य स्त्रीलिङ्गे एकम् एकं वाक्यं वदन्तु। सम्प्रति अन्तर्जालीया समस्या सर्वत्र अस्ति, न जाने किम् अभवत्। महिलायै अपि देशसेवा करणीया। महिलायै देशसेवा करणीया न अपि न महिलया। अत्र किमस्ति, तृतीया विभक्तेः प्रयोगः भविष्यति न। अनन्तरं भवितुं शक्नोति महिलया, महिलायै न, महिलया महिलायै सेवा करणीया। इदानीं समीचीनम्। अस्माभिः प्रार्थना करणीया। अस्माभिः प्रार्थना करणीया। शोभनम्। अरुण महोदय। अस्माभिः बान्धवसेवा पशुसेवा च करणीया। सेवा करणीया। अत्र स्त्रीलिङ्गे यत् पठितवन्तः तदेव तु अस्ति। पुल्लिङ्गे किमासीत्, पुल्लिङ्गपदमासीत्, नपुंसकलिङ्गे नपुंसकलिङ्गपदं, तेन आधारेणेव तु तत्र लिङ्गस्य निर्धारणं भवति। यदि कर्मवाच्य अस्ति तदा कर्मणः अनुसारं, यदि कर्म पुल्लिङ्गे तर्हि तत्र क्रिया अपि पुल्लिङ्गे भविष्यति। नाम यथा दृष्ट प्रचारः करणीयः न, दीपः ज्वालनीयः। तर्हि दीपः प्रचारः इति किमस्ति, पुल्लिङ्गे अस्ति, यतः ज्वालनीयः करणीयः इत्यादिकं भवति। यदि स्त्रीलिङ्गे अस्ति न, यथा वार्ता, सेवा, भावना न, भावना जागरणीया, तर्हि भावना अस्ति न तत्र स्त्रीलिङ्गे, अतः अत्रापि किं भविष्यति, स्त्रीलिङ्गे प्रयोगः भविष्यति। नपुंसकलिङ्गे यथा पूर्वं प्रथममेव पठितवन्तः नपुंसकलिङ्गे, तु नपुंसकलिङ्गे भवति कर्म। यत्र कर्म न भवति तत्र भावे प्रयोगः भवति। भावे किं भविष्यति, क्रिया नपुंसकलिङ्गे एव चलति न, तस्य प्रयोगः नपुंसकलिङ्गे एव भवति, पुल्लिङ्गे स्त्रीलिङ्गे न भवति। यतोहि तत्र कर्म अस्ति एव न, नाम अकर्मकधातुषु प्रयोगः यदा भवति तदा तत्र कर्म नास्ति, तदर्थं क्रिया नपुंसकलिङ्गे एव भवति। तर्हि कः वदिष्यति, स्त्रीलिङ्गे वाक्यानि भवतां न गच्छन्ति। अस्माभिः संस्कृतं वदनीयम्। संस्कृतं वदनीयम्। संस्कृतम् अस्ति न, अतः वदनीयम्। थापू चौधरी। अस्माभिः पूजा करणीया। अस्माभिः पूजा करणीया। सम्यक्। अस्माभिः किं का न करणीया, क्रोधा न करणीया। तत्र किमस्ति, अस्माभिः केवलं सर्वे अस्माभिः एव न, नाम तृतीया विभक्तेः प्रयोगः भवति। तर्हि एकवचनं, द्विवचनं, बहुवचनं, अस्मद्रूपाणि अपि सन्ति, युष्मद्रूपाणि अपि सन्ति, अन्यानि अन्यपदानामपि, नाम अन्यपुरुषस्य यदा प्रयोगं कुर्मः तेन माध्यमेन अपि तु कर्तुं शक्नुमः न, तेन ताभ्यां तैः, तया ताभ्यां ताभ्यः इत्यादिकमपि तु तत्र प्रयोक्तुं शक्नुमः। अतः तदपि भवन्तः नाम केवलम् अस्माभिः एव करिष्यन्ति, अनेन लाभः नास्ति। यथा व्याकरणिकं ज्ञानं नास्ति तावत्पर्यन्तं तु चलति एकवचने बहुवचने च, किन्तु यदा प्रौढाः भवन् तर्हि किं द्विवचनस्य प्रयोगं न करिष्यन्ति, करिष्यन्ति, करणीयमपि।
आरंभिके काले केवलम् एकवचनस्य बहुवचनस्य च प्रयोगः द्वयोः। शशांक महोदय। आद्य सरस्वती वंदना संस्थान गीतिका ध्येय च ओम न करणीया न करणीय न अभवत् इति तु वक्तुं शक्नोति। अत्र अद्य अस्माभिः अथवा युष्माभिः ध्येयमन्त्रः अथवा भवद्भिः अद्य भवद्भिः सरस्वती वंदना इतोपि किं संस्थानगीतिका च न कृता। अत्र किमस्ति प्रत्ययस्य प्रयोगः अनियर प्रत्ययस्य प्रयोगः करना चाहिए न चाहिए तु इदानीं विधिलिंग लकारस्य करणीयः करणीया करणीयम् अनियर प्रत्ययस्य प्रयोगः यदा भवति तत्र भावे प्रयोगः भवति अथवा कर्मणि प्रयोगः भवति। तो अत्र किन्तु भवान् यद् उक्तवान् वाक्यं तस्मिन् किम् अस्ति आज नहीं हुई भूतकाले प्रयोगः भवति न अतः तत्र कृता ता प्रत्ययस्य प्रयोगं कुर्मः कृतः कृता कृतम्। अस्माभिः अद्य वन्दना न कृता न एवं। चलन्तु वाक्यानि तदर्थमेव वदामि वाक्यानि वदिष्यन्ति तदा एव दोषाणां परिष्कारः भविष्यति तदैव ज्ञानं भविष्यति यत् किं वदन्ति सम्यक् वा न। पार्वती महोदय। वाक्यं न वदिष्यन्ति इत्युक्ते अहं चिन्तयामि यत् भवन्तः प्रौढाः ज्ञानम् अभवत्। नृपेण प्रजाः पालनीयाः। नृपेण प्रजाः पालनीयाः। आम् समीचीनम्। अध्ययनं करणीयम्। किम्? छात्राभिः अध्ययनं करणीयम्। छात्राभिः अध्ययनं करणीयम्। नपुंसकलिङ्गे सम्यक् एव। नाम स्त्रीलिङ्गस्य अपि चलति मिश्रणं कृत्वापि तु भवन्तः वाक्यानि वक्तुं शक्नुवन्ति न। इदानीम् अहं पदम् उच्चारयामि भवन्तः तत्र किं भविष्यति करणीयः करणीया करणीयं किं भविष्यति इति भवन्तः वदन्तु। ध्यानं किन्तु पूर्णं वाक्यं ध्यानं करणीयम्। प्रगतिः प्रगतिः करणीया। स्नानं स्नानं करणीयम्। अभ्यासः अभ्यासः करणीयः। युद्धं युद्धं तु करणीयमेव। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवाः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय न। तर्हि युद्धं न करिष्यन्ति चेत् अवश्यमेव अन्यथा तत्र पश्यन्तु हिन्दूनां किमस्ति उदारभावना अस्ति सर्वदा उदारभावं प्रदर्शयन्ति तस्मादेव अन्ये लाभं स्वीकृत्य अरे ये तो कुछ करेंगे नहीं न या कर पाएंगे नहीं ये भी उनकी मंशा हो सकती है कुछ नहीं कर पाएंगे। तदर्थमेव इदानीं पश्यन्तु सर्वत्र यत्र अन्येषां बहुलता अस्ति यत्र तेषां किञ्चित् संघटनं भवति तत्र सर्वत्रापि हिन्दूनां कृते महोदय अद्य तत्र न गच्छतु। तत्र न गच्छामि केवलं विषयोपस्थापनमेव करोमि। ममापि भवति यत् अधिकाधिकं पाठयामि किन्तु यथा तत्र आगतः विषयः तो चलतु। कौन बोला ये अभी महोदय तत्र न गच्छतु? अरे चलतु कः उक्तवान् तस्मिन् विषये विचारः न करणीयः। सेवा नहीं महोदय हम आपको गाइड नहीं कर सकते क्या करना है क्या करना नहीं है। भवतु चलतु किमस्ति अहम् अत्र गुरुत्वं न चिन्तयामि बहु
केवलम अनुशासन पूर्वकम कक्षा स्यात्। हाँ, यदि अहं बहिः गच्छामि चेत् भवन्तः बोधयितुं शक्नुवन्ति, महोदय आगच्छतु, न अन्यत्र न गच्छतु। किन्तु केवलम अनुशासन पूर्वकम, यथा अंजलि महोदया मध्ये मध्ये बाधां कुर्वती आसीत्, अतः तां ब्लॉक कृत्वा बहिः कृतवान्। किमपि प्रष्टुम् इच्छन्ति चेत् तत्र विकल्पः अस्ति, हस्तम् उत्थापयन्तु। भवन्तः चिन्तयन्ति मैं ही सबसे पहले बोलूं, मैं ही हमेशा बोलूं, तो एतद् आवश्यकं नास्ति। यः जानाति अहं जानामि, बहवः अत्र सन्ति ये प्रायः समीचीनतया वाक्यं वदिष्यन्ति, वक्तुं शक्नुवन्ति, समर्थाः सन्ति, किन्तु बारं बारं तेषां प्रथममेव नाम न स्वीकरोमि, येन अन्येषामपि अभ्यासः स्यात् न। किन्तु एकः कश्चित् चिन्तयति मेरा ही नाम ले बार बार, तु तथा न भविष्यति किमपि। चलन्तु, तर्हि विचारः करणीयः। अस्मिन् सन्दर्भे विचारः, कस्मिन् सन्दर्भे विचारः करणीयः तत्र न गच्छामि। स्वच्छता करणीया। स्वाध्यायः, इदानीम् अत्र पदानि सन्ति, भवन्तः एकम् एकम् अत्र दृष्ट्वा अपि वाक्यं वक्तुं शक्नुवन्ति अथवा अन्यानि वाक्यानि वक्तुं शक्नुवन्ति। केवलम् अहं पद स्तरे अभ्यासं कारयामि तेन कार्यं न भविष्यति। यावत् भवन्तः स्वयमेव एकः वाक्यं न वदिष्यति, तर्हि कः सर्वप्रथमं वदिष्यति, हस्तम् उत्थापयेत्। प्रिया महोदय। मया अद्य कक्षायाः सूची करणीया। कक्षायाः सूची करणीया। कक्षायाः सूची, अत्र तु मन्ये तब्यत् प्रत्ययस्य प्रयोगः सम्यक् भविष्यति। सूची निर्मातव्या न, तत्रापि एवमेव प्रयोगः भवति न, तदर्थं किञ्चित् ज्ञानम् अवगमनम् आवश्यकं। तब्यत् प्रत्ययस्य प्रयोगः भविष्यति अथवा अनियर्, तब्यत् तब्यानियरः इति सूत्रमस्ति, तेन आधारेण चलतु। समीचीनम्, उत्तमं। शिक्षानायक। युष्माभिः सत्संगतिः करणीया। सत्संगतिः करणीया। चारुलता महोदया। सैनिकैः युद्धाभ्यासः करणीयः। सैनिकैः, किमर्थं सैनिकैः? अस्माभिः अपि न, अस्माभिः युद्धाभ्यासः करणीयः। पूर्वं किमस्ति, पूर्वं गुरुकुलेषु सर्वविधशिक्षाः भवन्ति स्म, केवलम अध्ययनमेव न भवति स्म, मारकाट सब सिखाते थे। अर्जुनस्य उदाहरणं पश्यतु, अथवा अन्येषामपि, ते शास्त्रेषु अपि पारंगताः। द्वितीयं यः राजा भवति, शासनं करोति स्म, तस्य तु विशेषरूपेण शिक्षा भवति स्म, सर्वविधव्यवस्था न, नाम अस्त्रशस्त्रं चालयितुं तु यः कोऽपि पठति स्म जानाति स्म। शास्त्रं न्यूनातिन्यूनं तत्र 25 वर्षं यावत् निश्चितमेव आसीत् गृहस्थाश्रमः। तर्हि राजा भवतु कश्चित् अथवा अन्यः न, यथा भगवतः श्रीरामस्य विषये चिन्तयन्तु, सः अपि पठितुं गतवान्, व्यवस्था आसीत्, तथापि मन्ये कस्मादपि कारणात् तस्य परीक्षणं कर्तुं, तस्य प्रयोगः अपि तु करणीयः। तदर्थं विश्वामित्रः आगत्य तत्र तौ द्वौ अपि गतवन्तौ विश्वामित्रेण सह न, परीक्षणमपि अभवत् अनेन आधारेण। तु कथनस्य आशयः शास्त्रेण सह शस्त्र चर्चा अपि करणीया। चलन्तु, शशांक महोदय। अहं सहयोगः करणीयः। मया सहयोग। अच्छा, अस्माभिः, अस्तु, सहयोगः करणीयः। अस्माभिः सहयोगः करणीयः। धापु चौधरी, बहुदिवसेभ्यः भवत्याः वार्तां न श्रुतवान्। मया कार्यं करणीयं। मया कार्यं करणीयम्। मया गणना करणीया। अस्तु, शोभनम्। एतस्याः ध्वनिः बहु मधुरा अस्ति, न जाने किमर्थं मह्यं बहु रोचते। मया श्लोकः पठनीयः। श्लोकः
पठनीयः। यदा पठति इति वदति तदा इतोपि आनन्दः आगच्छति। चलतु रीता सिंह महोदय। मया प्रतिदिनं कक्षां करणीया। कक्षां न, कक्षा करणीया। अनियर् प्रत्ययः अस्ति, अतः कर्म मध्ये तत्र द्वितीया विभक्तेः प्रयोगः न भविष्यति। प्रथमा एव। कर्मणि प्रथमा, अनुक्ते कर्मणि प्रथमा, उक्ते कर्तरि, अनुक्ते कर्तरि एतत् सर्वं पठितवन्तः न। उक्ते कर्मणि द्वितीय किं न तर्हि कथनस्य आशयः कर्मणि प्रयोगः अस्ति, तदा प्रथमा, कर्म मध्ये प्रथमा। अन्यः कः हस्तं स्थापितवान्? पाठः पठनीयः। किं पुनः महोदय? छात्रैः पाठः पठनीयः। छात्रैः पाठः पठनीयः। सम्यक्। प्रायः मन्ये हर्षदा महोदय अन्तिमरूपेण वाक्यं वदिष्यति, सीमा महोदय च। हर्षदा महोदय पूर्वं। पाचिकया पाकः पचनीया पचनीयः, करणीया। पचनीयः, पाचनीयः द्वयमपि न। पाचन पक्तव्यः। तब्यत् प्रत्ययस्य अपि प्रयोगः भवितुं शक्नोति आनीय प्रत्ययस्य। तर्हि पाचनीयः, पाचिकया पाकः पाकनीयः, पाचनीयः। सीमा महोदय। मया प्रतिदिनं स्वाध्यायः करणीयः। अत्र प्रतिदिनं भवति, दिनं दिनम् इति प्रतिदिनम्। अव्ययीभावसमासः, अव्ययीभावसमासस्य प्रयोगः नपुंसकलिङ्गे एव भवति न। अतः प्रतिदिनः न, प्रतिदिनम्। अरुण महोदय। छात्रैः संस्कृत भाषायां वार्ता करणीया। अस्माकं दायित्वं, सम्यक् एव वदति भवान्, दायित्वम् अस्ति संस्कृतं पठामः किन्तु संस्कृतम् एव न वदामः। तर्हि किमर्थं संस्कृतं पठामः? आङ्ग्ले तु ये तत्र अनुचराः सेवकाः भवन्ति, नाम ये जलादिकं ददति न, ते अपि आङ्ग्ले प्रायः वदन्ति, अधिकाधिकाः। ग्राम्यक्षेत्रेषु तु न पश्यामः। आङ्ग्लशिक्षकः आङ्ग्ले वदति, तस्याः कक्षायां छात्राः अपि आङ्ग्ले वदन्ति, मे ऐ गो औट् सर्, कम् इन् सर् इत्यादिकं न। किन्तु संस्कृतं यः पाठयति तस्य दायित्वं किं? सः अपि तु अधिकं किमपि न करणीयं। प्रथम आरम्भिकस्तरात् यदा वयं कुर्मः, यथा शिक्षकरूपेण सन्ति, तर्हि रोल् नम्बर् अनुक्रमाङ्कं वदन्ति 1 2 3 इत्यस्य अपेक्षा 1 2 3 4 वारं वारं श्रवणं भविष्यति चेत् संख्यास्मरणे भविष्यति न। कश्चित् वदति यस् सर् स्थाने पुरुषः अस्ति चेत् उपस्थितोऽस्मि, अथवा उपस्थितः, महिला अस्ति स्त्रीलिङ्गे अस्ति चेत् उपस्थितास्मि अथवा उपस्थिता, एतावदेव। यस् सर् स्थाने यस् सर् यस्मयम्, सर् मयम् स्थाने महोदयः महोदया च। किञ्चिदेव परिवर्तनं तत्र करणीयम्, अधिकं न। एवं कृत्वा वयं संस्कृतम् अग्रे नेतुं शक्नुमः। केवलं भाषणे नैव न भविष्यति। भाषणकर्तारः बहवः सन्ति, स्वयमेव हिंदीयां पाठयन्ति, भाषण देने जाएंगे तो इसे बताएंगे, अपनी स्वयं की कक्षा नहीं करेंगे। तदर्थमेव नाम दृष्ट्वा बहु मनसि असन्तोषः भवति। विश्वविद्यालयेषु अस्ति स्थितिः, महाविद्यालयेषु आरम्भिकस्तरे तु समस्या अस्ति। हिंदी शिक्षकः संस्कृतं पाठयति, एका संस्कृतशिक्षिका अस्ति, सा हिंदीं पाठयति, आङ्ग्लं पाठयति। अधिकाधिकं संस्कृतस्य अपेक्षा तत्र तस्याः कक्षा भवति हिन्द्याम् अथवा आङ्ग्ले च। व्यवस्था एवं निर्मिता अस्ति, किं कर्तुं शक्नुमः। अब यः संस्कृतं न अधीतवान् सः हिन्दीं तु पाठयितुं शक्नोति संस्कृतशिक्षकः, किन्तु हिंदी संस्कृतं न अधीतवान् हिंदी शिक्षकः अथवा आङ्ग्लशिक्षकः अथवा अन्य शिक्षकः संस्कृतं पाठयति, कथं? तब वही पढ़ करके जो लिखा हुआ है या कहीं गाइड से वही जाके पढ़ाएंगे, ना बच्चों का मन लगेगा ना तो उनका मन लगेगा। स्वाध्यायः यदा कारणीयः अथवा करणीयः मनसि तथा भवेत्। अब यथा अरुण महोदयः
बहु किमपि पठन् भवति, तु तस्य इच्छा किमर्थं जागता? यतोहि यदा किञ्चित् भाषा आगच्छति तदा यथा अहं पूर्वं एकं कपिलदेव द्विवेदी महोदयस्य एकं पुस्तकम् अस्ति, अभिज्ञानशाकुन्तलस्य यत् पुस्तकं, तु तत् पुस्तकम् अहं तस्मिन् संस्कृतटीकाः अधः दत्ताः सन्ति, न पठन् आसम्। यदा किञ्चित् अहं संस्कृतम् अधीतवान्, पठितवान्, यदा वक्तुं समर्थः, तदारभ्य किञ्चित् मम सर्वत्र भवति संस्कृतम् एव पठामि। व्याकरणं पठामि चेत् संस्कृत काशिकावृत्तिः अथवा सिद्धान्तकौमुद्यां किम् अस्ति एतत् सर्वं, तो तेन प्रतीयते यत् कठिन तो हो गया है, लगता है कभी कभी ज़्यादा कुछ बता दे रहे हैं। अहम 2019 वर्षात् 2019 से ही मैं संस्कृत में प्रश्न बना रहा हूँ। अब दुर्भाग्यम तु मम अस्ति यत् प्रश्नस्य निर्माणं पूर्णं न जातं, नाम अधमकोटिः अस्ति। आरम्भं करोमि किन्तु अन्तपर्यन्तं न गच्छति तत्, अनन्तरं पुनः अन्यत् किमपि कार्यम् आगच्छति। यदा आयोगः अपि उत्तरप्रदेशस्य लोकसेवा आयोगः यः अस्ति, सः अपि तावत् ततः पूर्वं संस्कृते न कुर्वन् आसीत्, किन्तु अहम् अभ्यासं कुर्वन्। मम मित्रम् एकस्मिन् दिवसे वदन् आसम् कि मैं, तो उन्होंने कहा आपके प्रश्न बड़े कठिन रहते हैं। अहम् उक्तवान् एक ही प्रश्न है, अब उसी को 10 जगह दिए हैं, 10 प्रश्न बनाने की जगह एक ही जगह आप अथवा करके क्यों नहीं दे सकते हैं ना? कालिदासस्य ग्रन्थः अस्ति, कालिदासेन लिखितः, कालिदासः रचयिता अस्ति, लेखकः रचयिता अथवा अन्यत् किमपि रचना यदि आगच्छति, एकमेव उत्तरम् अस्ति, तर्हि एकत्रैव किमर्थं न तत्र स्थापयामः? तु अनेन अधिकाधिकाः प्रश्नाः अपि भविष्यति, अवगमनमपि भविष्यति, अनन्तरं द्विरुक्तिः अपि न भविष्यति। तु तथैव वयमपि प्रयत्नं कर्तुं शक्नुमः, किमपि कुर्वन्तु। प्रायः तस्मिन् किमस्ति, परीक्षा संबंधिनी सज्जता भिन्ना भवति, ज्ञानं भिन्नं भवति। आप परीक्षा में टॉप कर सकते हैं, पास हो सकते हैं, लेकिन ज्ञान जरूरी नहीं कि आपको उतना हो। तो तैयारी दूसरी चीजें हैं, परीक्षा में सफल होना दूसरा है और ज्ञान दूसरा। ज्ञान के लिए परिश्रम की आवश्यकता होती है और वह आपके प्रतियोगी परीक्षाओं से भिन्न होता। तो मम तथैव अस्ति, मम सज्जता तथा नास्ति परीक्षाणां। ज्ञानमस्ति यतोहि यत् पठामि पुस्तकं विस्तृतरूपेण पठामि, एकमेव पुस्तकं स्वीकरोमि आनन्देन आदिनं तदेव पठन् भवामि। रामायणस्य आरम्भं करोमि, आदिनं रामायणमेव पठन् भवामि। चलतु, अन्यत्र न गच्छामः, अग्रे अत्र आगच्छामः। अस्माभिः किं किं करणीयं, ध्यानं करणीयं, प्रयत्नः इत्यादिकं सर्वम् अभवत् एव मन्ये। तब्यत् प्रत्ययस्य प्रयोगः, तब्यत् प्रत्ययस्य अपि प्रयोगः भावे कर्मणि च भवति। अत्र तब्यत् प्रत्यये पश्यामश्चेत् तकारस्य लोपः भवति, तव्य एव अवशिष्टं भवति। यथा क्री धातुः अस्ति तब्यत् प्रत्ययः, अत्र कर्तव्यं, कर्तव्यः, कर्तव्या, क्रमशः नपुंसकलिंगे, पुल्लिंगे, स्त्रीलिंगे च अत्र रूपाणि सन्ति, अथवा भवन्तः पुल्लिंगे, स्त्रीलिंगे, नपुंसकलिंगे च कर्तुं शक्नुवन्ति यथा इच्छा। तर्हि क्री धातुः तब्यत् प्रत्ययः कर्तव्यः, कर्तव्या, कर्तव्यं। भू धातुः भवितव्यः, अत्र किमस्ति, इडागमः भवति, इट् इत्यस्य आगमः भवति, तदर्थम् अत्र भवि इति भवति। भवितव्यः, भवितव्या, भवितव्यम्। गम धातुः, चलन्तु अग्रे। गम धातोः प्रयोगे पुल्लिंगे गन्तव्यः, गन्तव्या, गन्तव्यम्। सम्यक्। पच धातुः वक्तव्यः, वक्तव्या, वक्तव्यम्। दृश्य धातुः तब्यत् प्रत्ययः दृष्टव्यः, दृष्टव्या, दृष्टव्यम्। दृष्टव्यः न द्रष्टव्यः, द्रष्टव्या, द्रष्टव्यम्। अग्रे अस्ति प्रच्छ धातुः, प्रच्छ धातुः प्रष्टव्यः, प्रष्टव्या, प्रष्टव्यम्। तर्हि अनेन आधारेण भवन्तः यत् पूर्वं पठितवन्तः तेनैव अत्र भविष्यति। भवन्तः तावत् एकम् एकं वाक्यं वदन्तु। यथा
अत्र पश्यन्तु केवलम् अहं धातूनाम् एकवारं कारयामि। पा धातुः अस्ति अथवा कश्चिदेकः पठेत्। कः पठिष्यति? रीता महोदया अथवा आनन्दकुमारी महोदया? महोदय पा धातु पा उत्कलनं तव्यत् पुल्लिंगे पातव्यः स्त्रीलिंगे पातव्या नपुंसकलिंगे पातव्यम्। अग्रेपि पठतु भवती एव रीता सिंह महोदय। स्था धातु तव्यत् प्रत्यय नपुंसकलिंग में स्थाव्यम पुल्लिंग स्थाव्यः स्त्रीलिंगम और स्थाव्यः। मोदी इसमें भी कर्म प्रथमा और कर्ता तृतीया में होगा ना? अत्रापि तव्यत् प्रत्ययपि तदेव वदन् अस्मि। कर्तरि कर्मणि अथवा भावे प्रयोगः भवति। तर्हि किं भविष्यति? अत्रापि कर्मणि प्रयोगः भवति, नाम तत्र कर्म भविष्यति यदा, तदा एकनिमेष संभवतः अत्र भावे प्रयोगः भवति किम्? चलतु। यदि कर्म अस्ति, कर्मणः अनुसारं पश्यामश्चेत् तत्र पुल्लिंगे स्त्रीलिंगे नपुंसकलिंगे कर्म नास्ति, भावे एव अस्ति, तदा नपुंसकलिंगे एव प्रयोगः भविष्यति। नाम दोनों ही अनिय तव्यत् प्रथमवाच्य भवेत् न? आम्, अत्रापि तथैव प्रयोगः भवति। अत्र किम् अस्ति? रुद् धातुः अस्ति। रुद् धातुः तत्र भवति रुदितव्यः, न रोदितव्यः, रोदितव्या, रोदितव्यं। स्मृ धातु मध्ये स्मर्तव्यः, स्मर्तव्या, स्मर्तव्यं। दा मध्ये समस्या एव नास्ति। जी धातु तत्र जेतव्यः, जेतव्या, जेतव्यम् इति भवति न? अत्र मन्ये अभ्यासः कुत्र अस्ति? अस्ति तु अनेन आधारेण एव वयम् अभ्यासं कुर्मः। एकं वाक्यं वदिष्यामः। अस्माभिः लेखः, एकं तु लेखनीयः, अनियर् प्रत्ययस्य प्रयोगः भवति न, लेखनीयः। किन्तु अत्र पाठः पठितव्यः। अस्माभिः पाठः पठितव्यः। अस्माभिः गीतं गातव्यम्। अस्माभिः लेखनी क्रेतव्या। अथवा अस्माभिः व्याकरणम्, अत्र व्याकरणम् अस्ति न, अतः पठितव्यम्। अनेन आधारेण वयम् अत्र प्रयोक्तुं शक्नुमः। एकम् एकं भवन्तः वाक्यानि वदन्तु। मने किञ्चित् अवगमनं न अभवत् किम्? हरि ओम्। ज्ञातवती महोदय। अस्तु, वदतु। श्रावकेन सहयोगः कर्तव्यः। श्रावकेन सहयोगः कर्तव्यः। अस्तु, अहं पठामि, वदामि। एकादशवादनपूर्वं मया गृहकार्यं करणीयम्। सम्यक्। गृहकार्यं तब्यत् प्रत्ययस्य प्रयोगः कुत्र? कर्तव्यं, कर्तव्यं, कर्तव्यं सम्यक् अस्ति। आम्। चलतु। अन्यः कः अस्ति? पार्वती महोदया। मया पत्रं लेखितव्यं, लेखितव्या। पत्रं लेखितव्यं। पत्रम् अस्ति न? हाँ, क्षम्यताम्। मया पत्रं लिखितम्। रीता महोदया। रामेण
सर्वे ज्ञातव्यः। इति समीचीनं नास्ति। सर्वैः ज्ञातव्या रामेण अपि वदति, अनन्तरं पुनः न रामः इति, रामः सर्वैः ज्ञातव्यः। महोदय राम कर्ता है अथवा कर्म? अथवा न, तत्र तु भविष्यति सर्वैः रामः अथवा राम, अत्र मन्ये ज्ञातव्यमेव भवेत्, कर्म तु तत्र नास्ति न। न ज्ञातव्यः एव भविष्यति, सर्वैः रामः ज्ञातव्यः इत्येव। हाँ महोदय। हर्षदा महोदय। महोदय वाटिकायां स्वच्छता अस्माकं दायित्वम्। वाटिकायां स्वच्छता अस्माकं दायित्वं। वाक्यं समीचीनं, किन्तु तब्यत् प्रत्ययस्य प्रयोगः कुत्रत्र? आनंद कुमारी कैप्टन महोदय। महोदय मया संस्कृत व्याकरणं ज्ञातव्यं पठितव्यं च। सम्यक्, समीचीनं। प्रिया महोदय। अस्माभिः रामायणस्य ग्रन्थः पठितव्यः। पठितव्यः, ग्रन्थः पठितव्यः। चारुलता महाराणा महोदय। अस्माभिः प्रश्नः प्रष्टव्यः। प्रश्नः प्रष्टव्यः, आम्। मया उत्तरं दातव्यम्। धापु चौधरी। सैनिकेन युद्धं कर्तव्यम्। युद्धः कर्तव्यः, युद्धः भवति न, सैनिकेन युद्धः कर्तव्यः। सीमा महोदय। अस्माभिः पुस्तकं पठितव्यम्। अस्माभिः पुस्तकं पठितव्यम्। अस्तु, पुस्तकं नपुंसकलिङ्गे, अतः पठितव्यं, समीचीनमेव। हर्षदा महोदय। महोदय मुझे ये पूछना था कि दायित्व तव्य प्रत्यय नहीं है। दायित्वमिति तु पदमस्ति न, दायित्व न, तत्र तब्यत् इति प्रत्ययं पश्यामः चेत् तत्र तब्य इति भवेत् न। यथा पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे च तव्यः तव्या तव्यम् इति भवति न। मूलरूपेण तब्यत् प्रत्ययः तकार हलन्त, हलन्त यदस्ति तस्य लोपः भवति, अनन्तरं तव्य इति अवशिष्टं भवति। क्रमशः पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे च अत्र प्रयोगः। दायित्व किमस्ति, तत्र दायित्वमध्ये तब्यत् प्रत्ययः नास्ति। कः प्रत्ययः, एक निमेषः अहं वदामि। तावत् अन्यः कश्चित् वदेत् वाक्यं। शशाङ्क महोदय। शशाङ्क महोदय। आं महोदय। वाक्यं, भवान् इदानीं बहु विश्रामं करोति। वाक्यं नास्ति महोदय। अहं जानामि। ध्यानं नास्ति महोदय। तदर्थमेव तु उक्तवान् न। चलति। शशाङ्क शुभाङ्ग महोदय, तदेव वदामि, यदि भवन्तः वीडियो ऑन कृत्वा उपविशन्ति चेत् ज्ञानं भवति। किं कुर्वन्ति, वीडियो ऑफ है, यत्किमपि कुर्वन्तु, न पठन्तु। मम तु दायित्वम् अस्ति, अतः पाठयन्नेव भवामि। अहं कुत्रापि गन्तुं न शक्नोमि, ऑफ करोमि तथापि। किन्तु भवन्तः यत्किमपि नाम वाट्सएप चालयन्ति, अन्यत् मया सह अर्धाङ्गिनी
वार्तालापं करणीया करणीया न तत्र करोति न तर्हि किमस्ति 1 घण्टां यावत् वदतु यत् सा वार्तालापं न कुर्यात् 1 घण्टातः परं वार्तां कर्तुं शक्नोति न अतः भवन्तः नाम 1 घण्टा एव तु अस्ति 1 घण्टां यावत् तावत् चिन्तयन्तु फेसबुक न चालयिष्यामि व्हाट्सएप न चालयिष्यामि किमपि तथा भवति चेत् द्रष्टुं शक्नुवन्ति किन्तु प्रयासः स्यात् पठनसमये पठनम् एव जीएस चौधरी महोदय अब मध्ये मध्ये यः न उत्थापयति तस्य नाम स्वीकरोमि किमर्थं येन ज्ञानं भवति यत् भवन्तः पठन्ति वा न अहं वदामि महोदय वदतु महोदय मया कार्यं कर्तव्यं सम्यक् कार्यं कर्तव्यं समीचीनं नपुंसकलिङ्गे मया द्रष्टव्यं किं पुनः मया चित्रपटलं दृश्यमपि समीचीनं दृश्यं द्रष्टव्यम् आम् समीचीनं नपुंसकलिङ्गं महोदय आम् धन्यवादः चित्रा राव महोदय अस्माभिः लेखनं लेखितव्यम् लेखनम् अत्र लेखः समीचीनः पदः लेखः लेखितव्यः न लेखनं तदा तु करणीयं लेखनं करणीयं विभज्य प्रयोगः भविष्यति इतः परं वयं विभज्य प्रयोगं पठिष्यामः तु विभज्य प्रयोगे तत्र भिन्नता या भवति तत् द्रक्ष्यामः चलन्तु मन्ये एतावत् तु सर्वे पठितवन्तः एव न अद्य विभज्य प्रयोगः इतः आरम्भः करणीयः अस्ति इतः पूर्वं तु वयं पठितवन्तः चलन्तु तावत् भवन्तः म्यूट् भवन्तु अन्ये अरुण महोदय किमपि वाक्यं वक्तुम् इच्छति छात्रैः अष्टाध्यायी काशिकावृत्ति च पठितव्या न तर्हि छात्रैः अष्टाध्यायी काशिकावृत्तिः च पठितव्ये न यतोहि अत्र स्त्रीलिङ्गे द्वयं चलन्तु शोभनं सम्यक् इदानीं वयं विभज्य प्रयोगं पठिष्यामः यथात्र किमस्ति छात्रः चाकलेहं लेढि लेढि इति पदम् आगतं तदा अस्माकं ज्ञानमेव न भवति लेढि इत्युक्ते किम् यदा तदा एतेषां किञ्चित् सरलं रूपं पश्यामः लेढि इत्युक्ते लेहनं करोति यथा खाद्यपदार्थानां चतुर्धा विभागः भवति तस्मिन् एकम् अस्ति लेह्य न चूस्य चर्व्य खाद्य तो लेह्य अर्थात् किं भवति चाटना चूस्य चूसना न चाटने और चूसने में अंतर है चर्व्य चबाना चबा करके खाना न भक्ष्य यत् उच्यते न तु अत्र विभाजनं तथा अस्ति अतः छात्रः चाकलेहं लेढि लेढि यदा लेहनं करोति इति भवति सरलं किञ्चित् भवति अथवा माता पुत्रं बिभर्ति माता पुत्रं बिभर्ति बिभर्ति इत्युक्ते भरणं करोति तावत् एक निमेष अहम् एकम् इतोपि स्वस्य अन्विषामि विभज्य प्रयोगः कुत्र अस्ति अनेन किंचित अधिकं समीचीनं छात्रः चाकलेहं लेढि लेढि इत्युक्ते लेहनं करोति माता पुत्रं बिभर्ति अत्र बिभर्ति इत्युक्ते यदा भरणं करोति इति अगच्छति सम्यक् ज्ञानं भवति बिभर्ति भरणं करोति अत्र
एवमेव अत्र धातवः अत्र दत्ताः सन्ति। अनेन आधारेण वयम् एतेषां विभज्य प्रयोगं पश्यामः। एते विभज्य प्रयोगं किमर्थं? यत् कठिनताम् अनुभवामः तत्र किञ्चित् सरलता भवति, अनेन ज्ञानं शीघ्रं भवति, सरलतया भवति। यथा माति मापनं करोति, माति वदन्तु भवन्तः। मापनं करोति, मृदते मर्दनं करोति, पिनष्टि पेषणं करोति, नेदति निन्दां निन्दां करोति, धत्ते धारणं करोति, पुष्णाति पोषणं करोति। अग्रे आगच्छामः। एवमेव सीव्यति अच्छा, भवन्तः केवलं पठन्ति, अनेन आधारेण ज्ञानं भवति वा न? मात् इत्युक्ते किं? मापनं करोति अभवत्। हिन्द्यां किं भविष्यति? नाप्ना माति, मर्दते मृदते मर्दन करना ना, मर्दन करना। पिनष्टि पीसना, सम्यक्। नेदति नेदति तु अत्र स्पष्टता अस्ति, धारणं करोति, पुष्णाति, अत्र समस्या नास्ति। सीव्यति सीलना, सीवनं करोति। इदानीं संस्कृतेन एव वदन्तु। मथ्नाति मथनं करोति, ग्रथ्नाति ग्रथनं करोति, आकृषति आकर्षणं करोति, संकलयति संकलनं करोति, प्रत्यर्पयति प्रत्यर्पणं करोति, आह्वयति आह्वानं करोति, प्रक्षालयति निर्दिशति अहं निर्दिशति पृच्छामि विचारं करोति। ये देखिए, ध्यानेन शृण्वन्तु। अहं किं पृच्छन् अस्मि तदेव वदन्तु। अन्यत् किमपि वक्तुम् इच्छन्ति चेत् म्यूट् कृत्वा म्यूट् भवन्तु, यत् वदन्तु, समस्या नास्ति। न अवगच्छति अवगमनं करोति, संगृह्णाति। अत्र अहं तदर्थमेव उच्चारणं करोमि येन भवतामपि उच्चारणं सम्यक् स्यात्। संगृह्णाति, गृह्णाति, संगृह्णाति, न अशुद्धम् उच्चारणं न चलन्तु। निर्माति निर्माणं करोति। अत्र किमस्ति? अनन्तरं का अस्ति, अतः एवं भवति यत् अत्र उङ्गावति इति उच्चारणं भविष्यति। निर्माणं करोति, न निर्माणं करोति। तर्जयति ताडयति याचति व्ययति। अब एतेषां क्रियाणां मन्ये अहं चिन्तयामि भवन्तः वाक्यं वदन्तु न, कथं पूर्वम् इतोपि बोधयामि कथं प्रयोगः भवति न। इतोपि यतोहि कर्ता कर्म विषये ज्ञानं न भविष्यति चेत् किं भविष्यति? असम्यक् भवन्तः करिष्यन्ति किमपि। तर्हि एकनिमेष आगच्छामि तत्रैव। अब इदानीं वयम् एतेषां क्रियापदानां किं कृतवन्तः? विभागं कृतवन्तः। विभज्य प्रयोगम् अथवा विभागं कृतवन्तः। इत्युक्ते क्रियायाः विभज्य प्रयोगः अभवत्। क्रियायाः, कस्याः क्रियायाः? क्रियापदविषये वदति अत्र न चलति वार्ता। क्रियापदानां विभागः, अत्र क्रियायाः विभज्य प्रयोगः अभवत्।
यथा छात्रः चाकलेहं लेढि माता पुत्रीं बिभर्ति इति वाक्यद्वयमस्ति। अत्र लेढि इति चिन्तयामः, अत्र कर्ता छात्रः चाकलेहं कर्म, लेढि इति क्रियापदम्, माता पुत्रीं बिभर्ति इत्यस्मिन् पश्यामः चेत् माता कर्ता कर्तृपदं, पुत्रीम् इति कर्मपदं, बिभर्ति इति नाम क्रियापदं। तु अत्र क्रियापदं वाक्यद्वयेषु कुत्र अस्ति? क्रियापदं लेढि बिभर्ति। लेढि बिभर्ति च, सम्यक्। कर्मपदं कुत्र? चाकलेहं पुत्रीं, न? कर्तृपदं कुत्र? अत्र तदेव उक्तमस्ति, अत्र चाकलेहं पुत्रीं च कीदृशं पदं? कर्मपदम्, न? तर्हि अत्र ध्यानं पश्यन्तु, कर्मपदे किमर्थम् अहं वदामि? यदा क्रियायाः विभज्य प्रयोगः भवति तदा कर्मपदस्य षष्ठी विभक्तिः भवति। अत्र पश्यन्तु, भिन्नवर्णः अस्ति, इतोपि उच्चैः किञ्चित् नाम फॉन्ट साइज बड़ा अस्ति, बृहत्। तो यदा क्रियायाः विभज्य प्रयोगं कुर्मः यत् कर्मपदं भवति तत्र षष्ठी विभक्तिः भवति। कथम् इति इतोपि वयम् उदाहरणपूर्वकं पश्यामः। कर्तृपदं छात्रः, कर्मपदं चाकलेहं, क्रियापदं लेढि इत्यस्य विभाजनं कुर्मः। लेढि इत्यस्य किं भवति? लेहनं करोति। लेहनं करोति, लेहनं करोति इति अभवत्। अत्र अनन्तरं वदति कर्मपदस्य का विभक्तिः? षष्ठी विभक्ति। षष्ठी। तर्हि अत्र चाकलेहं स्थाने किं भविष्यति? चाकलेहस्य। पूर्वं यत् पूर्वतनं वाक्यमासीत् छात्रः चाकलेहं लेढि, अनन्तरं यद् वाक्यं भविष्यति छात्रः चाकलेहस्य लेहनं करोति। यतोहि विभज्य प्रयोगं कृतवन्तः, अतः अत्र कर्मपदे षष्ठी विभक्तिः अभवत्। भवतां प्रश्नः भवितुं शक्नोति। पुनः द्वितीयम् उदाहरणम् अत्र पश्यामः। एतस्य भवन्तः बिभर्ति इत्यस्य किं भविष्यति? क्रियायाः विभज्य प्रयोगं कुर्मः तदा बिभर्ति इत्युक्ते भरणं करोति। तर्हि पुत्रीं मध्ये षष्ठी विभक्तिः भविष्यति। तर्हि कः अस्य वाक्यं वक्तुम् इच्छति? अथवा भवन्तः वदन्तु किं भविष्यति? पुत्र्याः। पूर्णं वाक्यं। माता पुत्र्याः भरणं करोति। पुत्र्यः किं भविष्यति? पार्वती महोदय। माता पुत्र्या भरणं करोति। पुत्र्या। दापू चौधरी किं भविष्यति? पुत्र्याः। पुत्र्याः इम् एतत् आनन्दकुमारी कैप्टन महोदय। माता पुत्र्याः भरणं करोति। इदानीं समीचीनम् उच्चारणं। माता पुत्र्याः भरणं करोति। पुत्र्याः, माता पुत्र्याः भरणं करोति। इदानीम् अत्र वाक्यानि दत्तानि सन्ति। भवन्तः एकं भवत्सु एकः एकस्य वाक्यस्य विभज्य प्रयोगं कृत्वा भवत्सु वदिष्यति। शिक्षानायक वदतु। अहं पुष्पं चयनं करोमि। अच्छा, नहीं न महोदय। अहं पुष्पस्य चयनं करोमि। अहं पुष्पं चिनोमि, अहं पुष्पस्य चयनं करोमि। चारुलता महाराणा महोदय। माता रसगोलकं निर्माति। माता रसगोलकस्य निर्माणं करोति। वाह, बहु शोभनम्। आगच्छामः तर्हि। खादयिष्यति वा न? आं महोदय, आगच्छन्तु। अस्तु, धन्यवादः। शशाङ्क महोदय।
अर्धांगिनी शाटिकां प्रक्षालयति। अर्धांगिनी शाटिकायाः प्रक्षालनं करोति। वार्तां न करोति किम्? कार्ये संलग्न। अस्तु। पार्वती महोदय। सः विषयस्य मण्डनं करोति। सः विषयस्य मण्डनं करोति। आनंद कुमारी कैप्टन महोदय। जी महोदय, वानराः फलार्थे वृक्षस्य आरोहणं करोति। फलार्थं वृक्षम् आरोहति। वानराः फलार्थं वृक्षाणाम् अथवा वृक्षस्य आरोहणं करोति। लीला अंबर खाने महोदय। लीला महोदय। कंटकम् उत्पाटयति। कृषकः कंटकस्य उत्पाटनं करोति। आम्, सम्यक्। रीता सिंह महोदय। कृषकस्य वपनं करोति। किम्? कृषकः बीजस्य वपनं करोति। कृषकः बीजस्य वपनं करोति। धापू चौधरी। धापू चौधरी। कालिदासः। कालिदासः काव्यस्य रचनां करोति। रचयति रचनां करोति। कालिदासः काव्यस्य रचनां करोति। प्रिया श्रीवास्तव महोदय। वानरः कदलीफलस्य खादनं करोति। अस्तु, वानरः कदलीफलस्य खादनं करोति। कदलीफलं खादति। चलन् तर्हि भवन्तः विभज्य प्रयोगविषये यत्र कर्मपदं यत्र भवति तत्र षष्ठी विभक्ति भवति, किन्तु समस्या तदा गच्छति यदा कश्चित् वदति यदा क्रियायाः विभज्य प्रयोगः भवति तदा कर्मपदस्य षष्ठी विभक्तिर्भवति, किन्तु यत्र कर्मपदमेव न संभवति, नाम तत्र कर्मपदम् अस्ति एव न इत्युक्ते सकर्मक क्रिया भवति तदा तु तत्र कर्मपदं भविष्यति, किन्तु यदि अकर्मक क्रिया अस्ति, कर्म अस्ति एव न, तदा समस्या उत्पन्ना न। तदा तत्र वदति कर्तृपदस्य षष्ठी विभक्तिर् तत्र भविष्यति। नाम कर्मपद स्थाने यत्र षष्ठी विभक्तिः भवति स्म तदस्थाने कर्तृपदं तु अस्ति एव, कर्ता तु भविष्यति एव। क्रियायाः विभाजनं कुर्मः, कर्म नास्ति किन्तु कर्ता अस्ति, तर्हि कर्तृपदे एव कर्तरि एव षष्ठी विभक्तिर्भविष्यति। इत्युक्ते अकर्मक क्रियायाः योगे कर्तृपदस्य षष्ठी विभक्तिर्भवति। अत्र वयं वाक्यं पश्यामः, यथा कर्तृपदमस्ति बालकः क्रियापदं वर्धते, यदा एतस्य विभज्य प्रयोगं कुर्मः किं भवति? वर्धनं भवति। अत्र ध्यानम् एवं दातव्यमस्ति, अत्र अकर्मक क्रिया अस्ति, अतः वर्धनं करोति इति न भविष्यति, वर्धनं भवति। ठीक, बढ़ता है, बढ़ना होता है, बढ़ना करता नहीं न। करोति तो कार्यम करोति, पठति पठनम करोति, कर्म है वहां, इसलिए करने की क्रिया चल रही। यहाँ पर कर्म है ही नहीं न, अतः भवति इत्यस्य प्रयोगः भविष्यति। वर्धनं भवति, वर्धते वर्धनं भवति। अधुना वदति यदि कर्मपदं नास्ति कर्तृपदे एव षष्ठी विभक्तिः तत्र भविष्यति, तर्हि बालकस्य, बालक इत्यस्य षष्ठी बालकस्य, बालकस्य वर्धनं भवति। बालकः वर्धते अथवा बालकस्य वर्धनं भवति। अत्र पश्यन्तु, संस्कृते बहुविध प्रकारेण वयं वाक्यानां निर्माणं कर्तुं शक्नुमः, वाक्यानि वक्तुं शक्नुमः। अग्रे पश्यामः, अग्रे एकं पदमस्ति कर्तृपदं, बालिका क्रियापदं नृत्यति, नाम बालिका नृत्यति इति पदम् अस्ति, वाक्यम् अस्ति।
अत्र नृत्यति इत्यस्य विभज्य प्रयोगं कुर्मः तदा नर्तनं भवति। तर्हि विभज्य प्रयोगं कृतवन्तः क्रियायाः, अतः कर्तृपदे अत्र षष्ठी विभक्तिः। तर्हि बालिकायाः नर्तनं भवति। ज्ञातवन्तः सर्वेपि? तर्हि इदानीम् एकम् एकं वाक्यं वयं वदिष्यामः। शिक्षकः पाठयति यत् छात्रस्य छात्रायां अवगमनं भवति। शिक्षकः पाठयति यतः अतः छात्राणां अवगमनं भवति। छात्राः अवगच्छन्ति अथवा छात्राणाम् अवगमनं भवति। सम्यक्। अथवा बोधनं भवति। बोधनं भवति। सम्यक्, उत्तमं। सम्यक् अस्ति। आम्। रीता महोदय। मातायाः शयनं करोति। मातायाः न, मातुः। अत्र शयनं करोति न, शेते इति अस्ति, तदा शयनं भवति। कर्म है ही नहीं तो करने का यहाँ कुछ मतलब ही नहीं है। कुछ किया जाएगा मतलब वहां कर्म होगा, यहाँ कुछ करने का ही नहीं है ना। अपन को कुछ नहीं करने का ना, भगवदंती अपन नहीं करेगा, तरी अपन को नहीं करने का अत्र न, कर्म नास्ति। अतः अत्र कर्तरि षष्ठी विभक्ति भवति इत्यस्य प्रयोगं कुर्मः, न तु करोति। मातुः शयनं भवति। धापू चौधरी। चोरस्य बार बार चोर पे आके अटक जा रहा है। मम अंतर्जालीय समस्या अस्ति अथवा तस्याः न जाने। चोरस्य अनन्तरं ध्वनिः न आगच्छति। चोरस्य धा एतावदेव आगच्छति। चलतु, मन्ये अन्तर्जालीय समस्या भवति। अवगतवान्। चोरस्य धावनं भवति न, चोरः धावति, चोरस्य धावनं भवति। आनंदकुमारी कैप्टन महोदय। जी महोदय। वनं सिंहस्य गर्जनं भवति। वने वने सिंहः गर्जति, वने सिंहस्य गर्जनं भवति। आम् महोदय। अग्रे कः वक्तुमिच्छति? प्रिया महोदया। लेखिकायाः लेखनं करोति। किम्? लेखिकायाः लेखनं करोति। लेखिकायाः लेखनं करोति। कथं? लेखिका का लेखन करता, लेखिका को ही लिख रहा है कि लेखिका लिख रही है? लेखनी के द्वारा लिख रही है। हाँ, तो लेखिन्या लिखति। लेखिन्या। अत्र अकर्मक क्रिया स्यात्, एतत् भवन्तः अत्र कर्म न स्यात्। तदैव लिखति, लेखनं करोति, तत्र तु अस्ति न लेखनं भवति इति, तु तत्र न लेखनं करोति। कर्म पदं तत्र संभवम्, अतः तन्न। अग्रे कः? पार्वती महोदय। आकाशे खगस्य डयनं भवति। आकाशे खगस्य डयनं भवति। चलन्तु, इदानीम् एतावदेव पर्याप्तम्। अधिकः समयः न यापनीयः अस्माभिः। अत्र एकं सुभाषितं वयं पठिष्यामः। सुभाषितं पठित्वा अग्रे चलिष्यामः। विरामः भविष्यति। तर्हि कः पठितुम् इच्छति? थापू चौधरी अस्ति अथवा अन्तर्जालीय समस्या एव?
भिन्न भिन्न प्रदेशेभ्यः अत्र सन्ति, अतः महोदय हाँ आज थोड़ा सा मुझे जल्दी जाना है, तो मैं जा सकती हूँ? गच्छतु। हमको भी जल्दी है, हम तो इच्छामि यत् नववादने एव कक्षा समाप्ता स्यात्। थोड़ा जल्दी जाना है इसलिए। अस्तु, चिन्ता मास्तु, गच्छतु भवती सुखेन। अहमपि केवलं निमेषाभ्यन्तरे एव समापनं करोमि, केवलं सुभाषितं पाठयित्वा गच्छतु। तर्हि धापू चौधरी नास्ति किं? राजस्थानस्य ध्वनिं वयं श्रोतुकामः। वदामि महोदय, अन्तर्जालसमस्यापि अस्ति। वदतु। गते पुनः कर्तव्यो, गतेषु पुनः कर्तव्यो भवितव्यं न चिन्तयेत्, वर्तमानेन कालेन परिवर्तन् विचक्षणाः। चलन्तु, अन्तिमे अन्य प्रदेशीयः का हर्षदा महोदय। गतेषु को न कर्तव्यो भवितव्यं न चिन्तयेत्, वर्तमानेन कालेन प्रवर्तन्ते विचक्षणाः। अस्य अर्थं पश्यामः। गतेषु को न कर्तव्यो भवितव्यं न चिन्तयेत्। गतः यत् अतीतं, यत् गतं, यत् समापितं, तस्मिन् संदर्भे शोकः न कर्तव्यः, शोकः न करणीयः। भवितव्यं न चिन्तयेत्, यत् भविष्यति तस्मिन् विषये चिन्तनमपि न करणीयम्। अत्र पश्यन्तु, तब्यत्तब्यनियरस्य कथं प्रयोगः, न तब्यत् प्रत्ययस्य प्रयोगः अभवत्। मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकहितं मम करणीयम्, अनियर् प्रत्ययस्य प्रयोगः। तो गते शोको न कर्तव्यो भवितव्यं न चिन्तयेत्, भविष्ये किं भविष्यति तस्मिन् संदर्भे अपि चिन्तनं न कुर्यात्। वर्तमानेन कालेन प्रवर्तन्ते विचक्षणाः। ये बुद्धिमन्तः जनाः भवन्ति, वो विद्वांसः भवन्ति, ते वर्तमानेन कालेनैव प्रवर्तन्ते, नाम तेषां प्रवर्तनं, तेषां गमनं वर्तमानकालेनैव सम्बद्धं भवति। ते वर्तमानकालं दृष्ट्वा एव कार्यं कुर्वन्ति, न यत् अतीतं तस्मिन् विषये दुःखं न प्रकटयन्ति, यत् भविष्यति तस्मिन् विषये शोकं न कुर्वन्ति, चिन्तनं न कुर्वन्ति। अतः वर्तमानकालं दृष्ट्वा कार्यं करणीयम्। तर्हि अद्य पार्वती महोदय शान्तिमन्त्रं वदतु। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ओम शांति शांति शान्तिः। अस्तु, धन्यवादः सर्वेभ्यः अपि नमो नमः। इदानीं नमो नमः महोदय। कस्यचित् प्रश्नः तु नास्ति? प्रश्नानाम् उत्तराणि अहं दातुं, नाम अत्र अन्तर्जालीय समस्या भवति। द्वितीयं चिन्तयामि, अधिकाधिकं पाठयामि येषु दिवसेषु। मम पाठ्यक्रमः किञ्चित् पृष्ठे, प्रायः इदानीं तु यावत् पाठयामि तावत् समीपम् एव प्राप्तवान् अस्मि, न? महोदय एकं प्रश्नं पृच्छामि। पृच्छतु। कई बार सोचा लेकिन ध्यान नहीं रहता था। वो आज उसमें जैसे शोका होगा ना, शोका संधि होकर शोको हो गया है, और कर्तव्यो, तो ये जो विसर्ग होगा जो हुआ, ये कौन सी संधि का नियम है? ये आपने बता तो दिया। व्यंजन संधि जब पढ़ेंगे, विसर्ग संधि पढ़ेंगे, तो उसमें हम लोग इसको देखेंगे ना कि कहाँ पर विसर्ग के स्थान पर ओकार हो जाता है। विसर्ग है ना, तो विसर्ग संधि से संबंधित हो गया। आरंभ में क्या है, स्वर के पश्चात स्वर आए तो स्वर संधि, उसमें बाध्यता है कि स्वर के बाद स्वर ही आना चाहिए, उन्हीं में संहिता होने पर स्वर संधि होगी। यदि व्यंजन के पश्चात स्वर या व्यंजन आए, ठीक, तो वहां पर व्यंजन संधि होगी। आरंभ में व्यंजन आवश्यक है, प्रथम वर्ण, द्वितीय वर्ण स्वर हो अथवा व्यंजन हो, कोई मतलब नहीं। फिर विसर्ग संधि जब आएगी, विसर्ग संधि में पढ़ेंगे हम लोग क्या,
विसर्ग प्रथम वर्ण विसर्ग हो, उसके पश्चात स्वर या व्यंजन हो। ये 5 प्रकार से, 2 स्थितियां विसर्ग में, 2 स्थितियां व्यंजन में और स्वर में एक ही, स्वर के बाद स्वर ही। ये 5 स्थितियों में संधियां होती हैं। इस संधि पहले अभी कारक की कक्षा आरंभ कर रहा हूं, 1-2 सत्र हो चुके हैं। आज लाइव करने का प्रयास किया था, किंतु पता नहीं क्या इस समय अंतर्जालीय समस्या आ गई है अथवा लैपटॉप में समस्या है, समझ में नहीं आ रहा है, किसी कारणवश अभी चल नहीं रहा है कुल मिला करके, तो कक्षा हो नहीं पा रही। कारक के बाद संधि जब चलेगी तो उसमें विस्तृत वर्णन है, इसलिए मैं सोचता हूँ बारंबार, अब मेरी ये आदत है कि एक बार चालू करता हूँ तो फिर कुछ विषय अधिक हो जाता है ना। अतः अथवा अद्य हम सूत्रादिकं विलिख्य यदि समयमेव न प्राप्नोमि इतः परं गच्छामि, सायंकाले आगच्छामि, अनन्तरम् अन्यत् कार्याणि भवन्ति, अन्ये अपि दूरवाणीं कृत्वा अन्यत् कार्यं ददति, ये कर दीजिए वो कर दीजिए, तस्मात् समस्या भवति। चलतु। महोदय धन्यवाद। महोदय